नमो नमः। शुभ संध्या। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एषः संस्कृत भाषा दक्षता पाठ्यक्रम वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृत भाषा दक्षता पाठ्यक्रमः पाठ्यपुस्तकम् अस्ति व्यवहार प्रदीपः प्रथमः भागः। प्रथमभागस्य वयं द्वितीयं पाठं पठामः। किञ्चित् परीक्षणार्थम् अहं पृच्छामि, प्रथमपाठः अस्ति तस्य पाठ्यबिन्दुः कः? स्मरन्ति वा? कः वदति? अजन्तपुल्लिङ्गशब्दाः। सुन्दरं, बहु उत्तमम्। अजन्तपुल्लिङ्गाः शब्दाः। अजन्तपुल्लिङ्गशब्दाः। हा। द्वितीयः पाठः अस्ति तस्य पाठ्यबिन्दुः कः? अजन्तस्त्रीलिङ्गशब्दाः। अजन्तस्त्रीलिङ्गशब्दाः। सुन्दरं। द्वितीयपाठस्य पाठ्यबिन्दुः अस्ति अजन्तस्त्रीलिङ्गाः शब्दाः। अजन्तपुल्लिङ्गाः शब्दाः, अजन्तस्त्रीलिङ्गाः शब्दाः। तर्हि अजन्तस्त्रीलिङ्गशब्दानाम् एषः पाठः द्वितीयपाठः। अस्माकं ज्ञानं भवतु अजन्तपुल्लिङ्गाः शब्दाः, अजन्तस्त्रीलिङ्गाः शब्दाः प्रायः दर्शनेन समानाः सन्ति, देखने में समानाः सन्ति, किन्तु भेदः अस्ति तेषां मध्ये। तर्हि अधुना प्रारम्भकाले वयं तेषां शब्दानां सूचीनिर्माणं कुर्मः। पुल्लिङ्ग शब्दाः के के? प्रथमपाठे वयं पठितवन्तः, ते पुल्लिङ्ग शब्दाः सन्ति। तर्हि तेषां शब्दानाम् एकाम् आवलीम्, एकां सूचीं कुर्मः, एकस्मिन् पृष्ठे लिखामः। इकारान्त पुल्लिङ्गाः शब्दाः। द्वितीयपृष्ठे वयम् उकारान्त पुल्लिङ्ग शब्दानाम् अर्थसहिताम् आवलीं कुर्मः, सूचीनिर्माणं कुर्मः। तृतीयपृष्ठे वयं ऋकारान्त शब्दानां सूचीनिर्माणं कुर्मः। तर्हि इकारान्त पुल्लिङ्ग शब्दाः 10 शब्दाः शीघ्रं गणयित्वा वक्तुं शक्नुवन्ति वा? 1 2 3 10 शब्दाः इकारान्त पुल्लिङ्ग शब्दाः। कः वदति इकारान्त पुल्लिङ्ग 10 शब्दान्? अहं वदामि महोदय। आम्, वदतु कृपया। जयश्री महोदय। इकारान्त पुल्लिङ्ग शब्दाः कविः, रविः, मुनिः, गिरिः, हरिः, कपिः, अग्निः, व्याधिः, उपाधिः, अतिथिः, नाभिः। सुन्दरं, बहु उत्तमम्। इकारान्त स्त्रीलिङ्ग 10 शब्दाः कः वदति? 10 शब्दान् कः वदति? अहं वदामि महोदय। आम्, श्वेता महोदय, स्वागतम्। मूर्तिः, भूमिः, कृतिः, बुद्धिः, संस्कृतिः, पङ्क्तिः, युवतिः, छदिः, जन्मभूमिः, श्रुतिः, स्मृतिः, मतिः। सुन्दरं, बहु उत्तमम्। 11 12 शब्दाः, बहु उत्तमम्। हाँ, इकारान्त पुल्लिङ्ग, इकारान्त स्त्रीलिङ्ग। अस्तु, प्रथमा विभक्त्याः रूपाणि, इकारान्त पुल्लिङ्ग शब्दानां विभक्तिरूपाणि, इकारान्त स्त्रीलिङ्ग शब्दानां विभक्तिरूपाणि। जयश्री महोदय, भवती कवि शब्दस्य रूपं वदति वा? प्रथमा विभक्तिरूपाणि आम्, कृपया। कवि, एकवचन कविः, कवि, कवयः। सुन्दरं। श्वेता प्रथमा महोदय। विभक्ति। हाँ, उत्तमं, बहु सुन्दरम्। इकारान्त पुल्लिङ्गः कवि शब्दः। इकारान्त पुल्लिङ्गः कवि शब्दः। अन्तर्निर्देशः, लिङ्गनिर्देशः, शब्द निर्देशः। इकारान्तः अन्तर्निर्देशः, पुल्लिङ्गः लिङ्गनिर्देशः, कवि शब्दः शब्दनिर्देशः। श्वेता महोदय, मूर्ति शब्दः, मूर्ति शब्दस्य रूपाणि वदति वा? आं महोदय। कृपया। प्रथमा विभक्ति रूपाणि
इकारान्तः इकारान्तः स्त्रीलिङ्गः मूर्तिः स्त्रीलिङ्गः मूर्तिः शब्दः मूर्ति शब्दः मूर्तिः शब्दः न मूर्ति प्रातिपदिकम् मूर्तिशब्दः प्रथमा एकवचनं प्रथमा एकवचनं मूर्तिः द्विवचनं मूर्ति बहुवचनं मूर्तयः सुन्दरं पश्यन्तु कविः मूर्तिः कवि मूर्ति कवयः मूर्तयः रूपे प्रथमा विभक्ति मध्ये रूपे भेदः नास्ति प्रथमा विभक्तेः रूपाणि समानानि किन्तु अग्रे गत्वा यदा द्वितीया विभक्तिं वयं पठिष्यामः बहुवचनम् आगच्छति द्वितीया विभक्तिः बहुवचनं तत्र भेदः भविष्यति तस्मात् पूर्वं समानता अस्ति किन्तु लिङ्गभेदः अस्ति तर्हि कुत्रचित् अपि रूपभेदः भवति एव एषः कविः एषा मूर्तिः सर्वनाम शब्दस्य प्रयोगः एकः कविः एका मूर्तिः संख्यावाचक विशेषणम् अथवा श्रेष्ठः कविः श्रेष्ठा मूर्तिः एवं प्रकारेण विशेषण संख्यावाचक विशेषणम् अथवा सामान्य विशेषणम् अथवा सर्वनामवाचक विशेषणं तेन एतस्य भेदः भवति एषः पुल्लिङ्ग शब्दः अथवा एषः स्त्रीलिङ्ग शब्दः यदा प्रयोगं कुर्मः तदापि एतत् ज्ञानम् आवश्यकम् एषः कविः अथवा एषा कविः विवेकः आवश्यकः एषा मूर्तिः अथवा एषः मूर्तिः अत्रापि लिङ्गज्ञानस्य कारणेन विवेकः भवति तत् सः विवेकः आवश्यकः अस्तु सुन्दरम् कपिः कपी कपयः ऋषिः ऋषि ऋषयः इकारान्त पुल्लिङ्ग शब्दं स्वीकृत्य एकवचने द्विवचने बहुवचने वाक्यं कः वदति कः वक्तुं शक्नोति जयश्री महोदया श्वेता महोदया च प्रयत्नं कृतवत्यौ एते द्वे त्यक्त्वा अन्यः नूतनः कोऽपि प्रयत्नं करोति वा कः प्रयत्नं करोति अहं प्रयत्नं करोमि जयश्री महोदया त्यक्त्वा नूतनः कोऽपि अन्यः कोऽपि वाक्य में बोलना है ना महोदय हाँ वाक्य रचना आवश्यक है किंतु आपको छोड़ करके आपने और श्वेता जी ने बोला है आप दोनों को छोड़ करके कोई दूसरे कोई नए हाँ रेखा महोदया स्वागत है मुझे बोला सर हाँ आपको हाँ कालिदासः प्रसिद्धः कविः सुंदर द्विवचने कालिदास प्रसिद्ध कवि कालिदास माघ प्रसिद्ध कवि सुंदर कालिदास माघ बाण प्रसिद्ध कवयः सुंदर बहु उत्तमः प्रयत्नः कालिदासः एकः कालिदासः प्रसिद्धः कविः बहु सुंदरम् कालिदासः प्रसिद्धः कविः कालिदासः माघः कालिदासः माघः च कालिदासः माघः च द्वौ कालिदासः माघः च कवि सुंदरम् कालिदासः प्रसिद्धः कविः माघः प्रसिद्धः कविः कालिदासः माघः च प्रसिद्धौ कवि प्रसिद्धः द्विवचनं प्रसिद्धौ कालिदासः माघः च प्रसिद्धौ कवि एवं बहुवचने पुनः वदति वा रेखा महोदय कालिदासः माघः बाणः च प्रसिद्धाः कवयः सुंदर बहु उत्तमम् स्पष्टं यत्र विशेषणम् अस्ति तस्यापि वचन परिवर्तनं विशेष्य समानं भवति प्रसिद्धः कविः प्रसिद्धौ कवि
प्रसिद्धाः कवयः। सुंदरम, बहु उत्तम। हाँ, ईकारांत स्त्रीलिंग शब्दः श्रुतिः, स्मृतिः, मूर्तिः, नीतिः। कः वदति वाक्यानि एकवचनं द्विवचनं बहुवचनं। यथा पुल्लिंगे अस्ति वाक्यं तथैव स्त्रीलिंगे कः वदति? अहं वदामि। हाँ, गीता महोदय स्वागतम्। रामः मूर्तिः सुन्दरः अस्ति। सुंदरम। रामः सीता च मूर्ति सुन्दरौ स्तः। सुंदरम, बहु उत्तम। राम लक्ष्मण सीता च मूर्तयः सुन्दराः सन्ति। सुंदरम, बहु उत्तम, उत्तमः प्रयत्नः। युवकः, युवकः सुन्दरः, युवकः सुन्दरः, युवती सुन्दरी, युवकः सुन्दरः, युवती सुन्दरी, पुरुषः सुन्दरः, महिला सुन्दरी। विशेषणमस्ति सुन्दरः। पुस्तकं, पुस्तकं सुन्दरं, चित्रं सुन्दरं। रामः मूर्तिः, रामस्य मूर्तिः। श्रीकृष्णः मूर्तिः, श्रीकृष्णस्य मूर्तिः। सीता मूर्तिः, सीतायाः, षष्ठी विभक्ति, सीतायाः मूर्तिः। लक्ष्मण मूर्तिः, लक्ष्मणस्य मूर्तिः। हाँ, सुंदरम। रामस्य मूर्तिः सुन्दरी अस्ति। सुन्दरः अस्ति न, रामः सुन्दरः अस्ति, रामस्य मूर्तिः सुन्दरी अस्ति। पुनः एकवारं प्रयत्नं करोति वा गीता महोदय? आम्। कृपया। रामस्य मूर्तिः सुन्दरी सुन्दर अस्ति। आम्, रामस्य सीतायाः मूर्ति सुन्दरी स्तः। सुन्दर। मूर्ति सुन्दर्यो आसन मूर्ति सुन्दर्यौ स्तः। सुन्दर्यौ स्तः। रामस्य लक्ष्मणस्य सीतायाः मूर्तयः सुन्दर्यः सन्ति। वाह, बहु सुन्दरं, बहु उत्तमम्। अस्तु, अन्यः महोदय, कः प्रयत्नः? महोदय, महोदय स्वागतम्। अत्र सुन्दरी भवति स्त्रीलिङ्गे, आम्, सुन्दरा न भवति। न, सुन्दरा न भवन्ति, सुन्दरी भवन्ति। आम्। हा, भवन्तः अन्यत्रापि शृण्वन्ति विश्वसुन्दरी। सुन्दरा इति नास्ति, कुत्रचित् आकारान्त स्त्रीलिङ्गशब्दः भवति, कुत्रचित् ईकारान्तः। तस्यापि एका व्यवस्था अस्ति, नियमः अस्ति। बालिका सुन्दरा भवति महोदय। न, बालिका सुन्दरी। स्त्रीलिङ्गे, सुन्दरी, आम्, स्त्रीलिङ्गे सुन्दरा इति शब्दः नास्ति। नास्ति। अन्यः कः प्रयत्नं करोति? एकं पुल्लिङ्ग शब्दं स्वीकृत्य वाक्यम्, एकं स्त्रीलिङ्ग शब्दं स्वीकृत्य कः करोति? वयं दक्षता छात्राः, दक्षता आवश्यकी, निपुणता आवश्यकी, तदर्थं वयं सम्यक् वदामः। भयं मास्तु। अग्निः उष्णः अस्ति। कः वदति? रेखाजी वदति अथवा वर्षा महोदय? अग्निः उष्णः अस्ति। उष्णः अस्ति, सुन्दरम्। अग्नौ
अग्नि दीर्घ में मात्रा अग्नि सुंदर सुंदर्यौ स्मः। अस्तु अग्रे। अग्नयः उष्ण उष्णयः सन्ति। सुंदरम, उत्तमः प्रयत्नः। अग्नि शब्दस्य एकवचनं द्विवचनं बहुवचनं वदतु। केवलम् अग्नि शब्दस्य। अग्नि अग्नयः। पुनः एकवारं सावधानं वदतु, दोषः मास्तु। पुनः सावधानं, शीघ्रता मास्तु। अग्निः हाँ, अग्निः अग्नि अग्नयः। उत्तमम्। अग्निः उष्णः अस्ति। उष्णः एतस्य एकवचनं द्विवचनं बहुवचनं। उष्णः उष्णौ उष्ण पुनः एकवारम्। उष्णः पुनः एकवारम्। उष्णः उष्णौ उष्ण बहुवचन उष्णा उष्णा आएगा पता नहीं। उष्णाः सम्यक् अस्ति। छात्रः छात्रौ छात्राः, उष्णाः बालकः बालकौ बालकाः, उष्णाः। सुन्दरम्। उष्णाः। अधुना वाक्यनिर्माणं करोतु। पुनः सावधानं, शीघ्रता मास्तु। ऋषिः कविः अस्ति। ऋषि कवि स्मः। ऋषयः कवयः सन्ति। सुन्दरम्। अस्ति अस्ति एतस्य एकवचनं द्विवचनं बहुवचनं। अस्ति स्मः सन्ति। पुनः एकवारम्। अस्ति स्मः सन्ति। कः पाठितवान्? कः अस्ति गुरुजी? अस्ति द्विवचनं। स्मः। हे भगवान, क्यों अस्ति और स्मः? अस्ति एक अस्ति हस्तौ स्तः। हस्त। अच्छा हस्त हस्त नहीं अस्ति बोल रही हो। अच्छा नेत्रम अस्ति। नेत्रे स्तः स्मः स्तः। अंगुली। ओके स्तः। भवती किम् उक्तवती जानाति वा? आपने क्या बोला था, स्मरति वा? एक बार स्मः बोला, एक बार स्तः बोला। नहीं, अलग अलग तीनों बार स्मः ही बोला है। कभी कभी हमें पता होता है कि मन में सही क्या है, किंतु बोलते समय हमारा ध्यान कहीं और होता है। एकाग्रता न भवति, अतः एवं सही लगता है सर। बहुत डिफिकल्ट है। बहुत डिफिकल्ट नहीं है, हम डिफिकल्ट उसको मान के चलते हैं। वो जैसा है वो वैसा ही है, भाषा जैसी है वैसी ही है। एक को कठिन लगती है, एक को सरल लगती है। अभ्यासेन एषः भेदः भवति। अभ्यास से हमारे मन में उसके प्रति जो धारणा बनी हुई है उससे होता है। तो थोड़ा सा हमें कंफर्ट जोन से बाहर निकलना है। अनुकूलताएं आवश्यक है, किंतु सभी जगह अनुकूलता ही नहीं, थोड़ी सी अलग भी परिस्थिति आए तो हमें तैयार रहना मानसिक रूप से। वही कठिन चीज आसान लगती है। करोड़पति बनना सरल है क्या? रेखा महोदय भवती याने अस्ति वा? रेखा पटेल, पृष्ठतः ध्वनिः बहु अस्ति। आपका माइक या तो हिल रहा है, गाड़ी में है या कहीं। यात्रायाम् अस्ति वा भवती? ध्वनिः स्पष्टः नास्ति। अस्तु, भवती अनन्तरं वदतु। रमेश महोदय। युवतीः
जनकेन संग आपणं गच्छति। जनकेन सह। सः आपणं गच्छति। सुंदर। युवती जनकेन सह आपणं गच्छतः। सुंदरम, बहु उत्तमम्। युवतयः जनकेन सह आपणं गच्छन्ति। सुंदरम, बहु उत्तम। उत्तम। अभी हमारे पास, हाँ गीता महोदय। इकारान् स्त्रीलिङ्ग शब्दस्य मूर्ति। वदतु। मूर्तिः। मन्दिरे मूर्तिः अस्ति। मन्दिरयोः मूर्तिः स्तः। मन्दिरेषु मूर्तयः सन्ति। सुंदरम, उत्तमः प्रयत्नः, उत्तमं, बहु सम्यक्। सत्यमस्ति। मन्दिरे मूर्तिः अस्ति। मन्दिरद्वयं, मन्दिरे मन्दिरयोः मूर्ति स्तः। मन्दिरेषु मूर्तयः सन्ति। एतत् सत्यं, किन्तु कदाचित् कुत्रचित् मन्दिरं बृहत् अस्ति, विशालम् अस्ति, तर्हि एकस्मिन् मन्दिरे मूर्ति स्तः। सत्यं वा? मन्दिरे मूर्ति भवतः सत्यं वा? संभवति वा? आं महोदय। श्रीरामस्य मन्दिरम् अस्ति, श्रीरामस्य सीतायाः च मूर्ति स्तः, संभवति। मन्दिरे मूर्तिः अस्ति, मन्दिरे मूर्ति स्तः, मन्दिरे मूर्तयः सन्ति। एवमपि संभवति वा वाक्यम्? महोदय। उभयविधमपि। अतः बहुवचनं मन्दिर शब्दस्य भवति एव, किन्तु अनिवार्यं नास्ति। हाँ, ध्वनि से आगे, किंतु यहाँ प्रवास नहीं है। चिंता मास्तु, भवती केवल हाँ, ऑनलाइन वर्ग अस्ति, तस्य एषः लाभः अस्ति। वयं कुत्रापि भवामः, वर्गम् अटेंड कर्तुं शक्नुमः। चिंता नास्ति, केवलं शृणोतु भवती। मन्दिरे मूर्तयः सन्ति, एवमपि सम्भवति। मन्दिरेषु मूर्तयः सन्ति, एतत् अपि सत्यं। समीचीनम्। इकारान्त शब्दानां रूपाणि सन्ति, तथैव उकारान्त पुल्लिङ्ग उकारान्त स्त्रीलिङ्ग शब्दानां रूपाणि स्वयं वक्तुं शक्नुमः वा? उकारान्त पुल्लिङ्ग शब्दानां रूपाणि कः वदति, कः प्रयत्नं करोति? रूपं केवलम् एकवचनं, द्विवचनं, बहुवचनं, रूपं। शिशुः शिशुः शिशवः। सुंदर, बहु उत्तमः प्रयत्नः। किंचित हाँ, विभुः विभुः। सुंदर। बाणवः। हाँ, यदा शब्दरूपं वदामः तदा परिचयं वक्तुं शक्नुमः वा पूर्वम्? उकारान्तः पुल्लिङ्गः भानुशब्दः, उकारान्तः स्त्रीलिङ्गः धेनुशब्दः, उकारान्तः स्त्रीलिङ्गः रज्जुशब्दः, अनन्तरं प्रथमा विभक्तिः, अनन्तरं रूपाणि। एवं व्यवस्थितरूपेण वक्तुं शक्नुमः वा? सम्भवति वा? उकारान्त पुल्लिङ्ग शब्दः इक्षुः इक्षु इक्षवः। सुंदर। इकारान्तः पुल्लिङ्गः इक्षुशब्दः, इक्षुशब्दः, अनन्तरम् इक्षुः इक्षु इक्षवः। सुंदर, बहु उत्तमम्। हाँ, अन्यः कः वदति पुल्लिङ्ग शब्दम्? अहं वदामि। स्वागतम्। उकारान्त पुल्लिङ्ग शब्दः पुल्लिङ्गः कः शब्दः? विष्णुः। उकारान्तः पुल्लिङ्गः
विष्णु शब्द विष्णुः शब्दः विष्णु शब्दः विष्णु शब्द विष्णुः विष्णु विष्णवः सुंदर बहु उत्तम पार्वती महोदय आं महोदय कृपया प्रभुः प्रभवः परिचयं वदति वा उकारान्त पुल्लिङ्गशब्दः पुल्लिङ्गः पुल्लिङ्गः शब्दः प्रभु उकारान्त शब्द पुल्लिङ्गः शब्दः प्रभु शब्द धीरे धीरे एकवचन पार्वती जी धीरे एकवचनं पार्वती जी उकारान्तः उकारान्तः पुल्लिङ्गः शब्दः पुल्लिङ्गः पुल्लिङ्गः प्रभु शब्दः शब्द प्रभु अहं वाचयामि एकवचन पार्वती जी अहं वाचयामि अनन्तरं वदतु बोलिए उकारान्तः आम् उकारान्तः पुल्लिङ्गः पुल्लिङ्गः साधु शब्दः धातु शब्दः प्रथमा विभक्तिः प्रथमा विभक्तिः साधुः धातुः साधु साधु साधवः साधवः उकारान्तः उकारान्तः पुल्लिङ्गः पुल्लिङ्गः प्रभु शब्दः प्रभु शब्दः प्रथमा विभक्तिः प्रभुः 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 प्रभु प्रभु प्रभवः प्रभवः उकारान्तः उकारान्तः पुल्लिङ्गः पुल्लिङ्गः शिशु शब्दः शिशु शब्दः शिशु शब्दः शिशु शब्दः प्रथमा विभक्तिः शिशुः शिशुः शिशु शिशु शिशवः शिशवः सुन्दरम् अधुना प्रयत्नं करोतु एकं शब्दं स्वयं वदतु धैर्येण वदतु शीघ्रता मास्तु उत्साहः भवति जोश भवति तेन सह जागरूकता विवेकः होश अपि आवश्यकं जोश और होश द्वयमपि अस्ति तर्हि शक्तिः भवति बलं भवति उकारान्तः पुल्लिङ्गः शब्दः जगद्गुरु जगद्गुरुः जगद्गुरु जगद्गुरवः सुन्दरम् उत्तमः प्रयत्नः अन्यः कः वदति उकारान्त स्त्रीलिङ्ग शब्दम् एवं परिचयपूर्वकं वदतु कः वदति अहं वदामि अन्यः कोऽपि दीपावली महोदया रेखा महोदया सर्वे उक्तवन्तः न उक्तवन्तः तेषु कोऽपि वदति वा स्त्रीलिङ्ग शब्दः धेनु प्रथमा विभक्ति धेनवः ध्वनिः सम्यक् नास्ति रेखा महोदय भवती केवलं ओके याने अस्ति तत् पृष्ठतः ध्वनिः अस्ति सः अधिकः अस्ति प्रबलः अस्ति तस्य कारणेन भवत्याः ध्वनिः न आगच्छति चिन्ता मास्तु भवती शृणोतु अन्ये ये सन्ति ते वदन्ति भवती स्वस्थाने अभ्यासं करोतु स्थित्वा तत्र वदतु याने किन्तु अधुना अत्र स्पष्टः ध्वनिः न आगच्छति अस्तु अहं वदामि आम् रमेश महोदय स्वागतम् उकारान्त शब्दः उकारान्तः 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 प्रथमम् एकवारं प्रथमम् अन्तं वदतु उकारान्तः इकारान्तः अथवा ऋकारान्तः अन्तिम किमस्ति तत्पूर्वम् उकारान्तः अनन्तरं तस्य लिङ्गम् अनन्तरं तस्य शब्दस्य लिङ्गम् अनन्तरं कः शब्दः गुरुशब्दः भानुशब्दः पितृशब्दः कः शब्दः
उकारान्तः स्त्रीलिंग शब्दः स्त्रीलिंगः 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 तनु शब्दः प्रथमा विभक्तिः तनोः तनु तनवः सुंदरम। तनु शब्दः, तनुः इत्युक्ते किम्? शरीरम् शरीरम। तनु शब्दः स्त्रीलिंगे। उकारान्तः स्त्रीलिंगः, स्त्रीलिंग शब्दः न स्त्रीलिंगः। स्त्रीलिंग अनन्तरं शब्दस्य नाम तनु शब्दः, धेनु शब्दः, रज्जु शब्दः। एवं। उत्तम। अस्तु, बहिः चलामः, इससे बाहर निकलते हैं। अत्र पाठः अस्ति भारतस्य प्रतिष्ठे द्वे। एतस्य गृहकार्यं सर्वे लिखितवन्तः। सर्वेषां गृहकार्यम् अभ्यासकार्यं पूर्णं वा? चैट बॉक्स मध्ये लिखन्तु आम् अथवा न। गृहकार्यं पूर्णम् अथवा न, एकवारं चैट बॉक्स मध्ये लिखन्तु। गृहकार्यं समयेन सह पूर्णं कुर्वन्तु। आगामी अगस्त मासे जुलाई मासस्य अन्ते अथवा अगस्त मासस्य प्रारम्भे अस्माकं परीक्षा संभवति अधुना वर्तमान परिस्थिति अनुसारम्। अतः अधुना आरभ्य नियमितम् अभ्यासं वयं कुर्मः। यत्र लोपः अस्ति, न्यूनता अस्ति, तत्सर्वं वयं दूरे कुर्मः। समयः अस्ति अधुना अस्माकं समीपे, एतस्य समयस्य सम्यक् सदुपयोगं कुर्मः। परीक्षा अस्ति, अतः धैर्यम् अपि आवश्यकं, विश्वासः अपि आवश्यकः, परिश्रम निमित्तं निष्ठा, परिश्रम निमित्तं सिद्धता अपि आवश्यकी। अनावश्यकं भयं मास्तु। परीक्षा अस्ति, कथं भविष्यति इति व्यर्थं चिन्तनं कदापि मास्तु। अस्ति परीक्षा, वयं सिद्धाः स्मः। समयः अस्ति, तस्य सम्यक् संयोजनं नियोजनं वयं कुर्मः। लेखनस्य अभ्यासं कुर्मः, गृहकार्यम् अस्ति पूर्णं कुर्मः, पठनस्य सम्यक् अभ्यासं कुर्मः इति सर्वं वयं पश्यामः। अस्तु, अग्रे चलामः। अत्र अभ्यासः सर्वेषां पूर्णः खलु, पाठस्य लेखनं? एतस्य पाठस्य सुभाषितानि कः श्रावयति? एतस्मिन् पाठे किं किं सुभाषितम् अस्ति, कानि सुभाषितानि सन्ति, कः वदति? अहं वदामि। अहं वदामि। किं नाम? जयश्री महोदया वदतु। सुभाषितं संस्कृतं नाम दैवी वाक्। वसुधैव कुटुम्बकं, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। उत्तरं यत् समुद्रस्य हिमाद्रिश्चैव दक्षिणं, वर्षं तत् भारतं नाम भारतीयत्र सन्ततिः। बहु सुन्दरं, बहु उत्तमम्। अन्यः कः वदति? श्वेता महोदय, भवती वदति वा? आं महोदय। हाँ, कृपया वदतु। संस्कृतं नाम दैवी वाक्। वसुधैव कुटुम्बकं, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं, वर्षं तद् भारतं नाम भारतीयत्र सन्ततिः। सुन्दरं, बहु उत्तमम्। अन्यः कः प्रयत्नं करोति? अर्चना महोदय, भवती वदति वा?
सुभाषितानि ओंकारः अस्ति वा? गीता मेहता, गीता महोदय, गीता पटेल भवत्यौ वदतः वा? आं महोदय। हाँ, गीता मेहता प्रथमं वदतु, अनन्तरं गीता पटेल महोदय। स्वागतम्। संस्कृतं नाम दैवी वाक् वसुधैव कुटुम्बकम् जननी जन्मभूमिश्च स्वर्गादपि गरीयसी भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारतीयत्र सन्ततिः। गीता पटेल महोदय। आं महोदय। सुभाषितं संस्कृतं नाम दैवी वाक् वसुधैव कुटुम्बकं जननी जन्मभूमिश्च स्वर्गादपि गरीयसी भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा उत्तरं यत् समुद्रस्य हिमाद्रे चैव दक्षिणं वर्षं तत् भारतं नाम भारतीयत्र सन्ततिः। सुन्दरं, बहु उत्तमम्। अन्यः कः वदति? अहं वदामि। आम्, स्वागतम्। दीपावली महोदय। सुभाषितं संस्कृतं नाम दैवी वाक् वसुधैव कुटुम्बकम् जननी जननी जन्मभूमिश्च स्वर्गादपि गरीयसी भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारतीयत्र सन्ततिः। बहु उत्तमम्। अन्यः कः वदति? मैं पढ़ती हूँ। आम्, सीमा महोदय, स्वागतम्। संस्कृतं नाम दैवी वाक् वसुधैव कुटुम्बकं जननी जन्मभूमिश्च स्वर्गादपि गरीयसी भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तत् भारतं नाम भारतीयत्र सन्ततिः। बहु सुन्दरम्। अन्यः कः वदति? आकृतिः, मीनाक्षी महोदय, रमेश महोदय। अहं वदामि। आम्, स्वागतं रमेश महोदय। संस्कृतं नाम दैवी वाक् वसुधैव कुटुम्बकं जननी जन्मभूमिश्च स्वर्गादपि गरीयसी भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारतीयत्र सन्ततिः। सुन्दरं, बहु उत्तमम्। अन्यः कः प्रयत्नं करोति? पार्वती महोदय। आं महोदय। शुचिः, आकृतिः, वैशाली महोदय, भवन्तः प्रयत्नं कुर्वन्ति वा? समीक्षा महोदय, पुष्पा महोदय, अर्चना महोदय। वदतु पार्वती महोदय। सुभाषितं संस्कृतं नाम दैवै वाक् वसुधैव कुटुम्बकं जननी जन्मभूमिश्च स्वर्गदपि गरीयसी भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा उत्तरं यत्
समुद्रस्य हिमाद्रेश्चैव दक्षिणां वर्षदत् भारतं नाम भारतीयत्र सन्ततिः। सुंदरम, बहु उत्तमम। अन्यः कः? अहं वदामि सर्। मीनाक्षी महोदय, स्वागतम्। संस्कृतं नाम देवी वाक्, वसुधैव कुटुम्बकम्, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तत् भारतं नाम भारतीयत्र सन्ततिः। बहु सुंदरम, उत्तमम्। धन्यवादः सर्। स्वागतम्, नमो नमः। अन्यः कोऽपि अस्ति वा? सर्वे अपि सुभाषितानाम् अभ्यासं कुर्वन्तु। सर्वे अपि वक्तुं प्रयत्नं कुर्वन्तु। सुभाषितानि अधुना एव वयं पठामः, उच्चारयामः, वक्तुं प्रयत्नम् अपि कुर्मः, लयेन गानम् अपि कुर्मः। किञ्चित् किञ्चित् नूतनं, किञ्चित् किञ्चित् नवीनं ज्ञानं वयं सुभाषित माध्यमेन प्राप्नुमः। ज्ञानं सुभाषितं यदस्ति संस्कृतभाषायाः अमूल्यः निधिः अस्ति। यत्र सुभाषितेषु बहुविधं ज्ञानं संक्षिप्तरूपेण, साररूपेण, लयबद्धरूपेण, काव्यरूपेण अस्माकं पूर्वजाः निहितवन्तः, स्थापितवन्तः। शब्दानाम् एव संग्रहः सुभाषितं नास्ति। सुभाषितं, सुष्ठु, सु इत्युक्ते सुष्ठु, सम्यक्, उत्तमं। भाषितं, उक्तं, वचनं, कथनं। सुंदरं वचनं, सुंदरी उक्तिः, सूक्तिः, सुंदरी, सु उक्तिः, सुष्ठु उक्तिः। सु इत्युक्ते सुंदरं, सुष्ठु। सुंदरं भाषितं, केवलं सुंदरं वचनमेव नास्ति, सुंदरं वचनं तु अस्ति एव, तत्र ज्ञानमपि पूर्णमस्ति। ज्ञानं विस्तृतं नास्ति, लयः भवति, तत्र अक्षराणां मर्यादा भवति। श्लोकः, काव्यं, तत्र अक्षराणां मर्यादा भवति। न केवलं मर्यादा, तत्र क्रमस्य अपि विशिष्टः एकः भागः भवति, अथवा विशिष्टः क्रमः तत्र सुभाषिते भवति। अतः तेन क्रमेण तेषु तावत् अक्षरेषु, तावत्सु अक्षरेषु एव तत् ज्ञानं पूरणीयं भवति। अपि च प्रायः अधिकांश सुभाषितानि सन्ति, तेषाम् अन्तिमभागः सुभाषितस्य साररूपः भवति। एकं चरणं, चरणद्वयं वा, यथा वसुधैव कुटुम्बकम् इति पूर्णं सुभाषितं भिन्नम् अस्ति, किन्तु तत्र अन्तिमं चरणमस्ति वसुधैव कुटुम्बकं। वसुधा एव, वसुधा इत्युक्ते पृथ्वी, वसुधा एव अस्माकं कुटुम्बम् अस्ति। कुटुम्बं विशालं न, कुटुम्बकं लघुपरिवारः अस्ति। 8 अक्षरेषु पूर्ण सुभाषितस्य सारांशः अस्ति। एवमेव जननी जन्मभूमिश्च इति यत् पदमस्ति, तदपि जननी जन्मभूमिश्च स्वर्गात् अपि गरीयसी। अत्र 16 अक्षरेषु अर्धसुभाषिते पूर्णसुभाषितस्य सारांशः अस्ति। एवं प्रकारेण वयम् अत्र सुभाषितानि पठितवन्तः। सुभाषितानि अवगच्छामः अपि, तेषाम् अर्थमपि अवगन्तुं प्रयत्नं कुर्मः। जननी इकारान्तः स्त्रीलिङ्गः शब्दः। जन्मभूमिश्च उच्चारणमस्ति जन्मभूमिः च, जन्मभूमिश्च श, जन्मभूमिश्च च। तर्हि जन्मभूमिः ह्रस्व इकारान्त स्त्रीलिङ्गः शब्दः। दीर्घ इकारान्तः स्त्रीलिङ्ग शब्दः जननी।
संस्कृतं नाम दैवी वाक्। दैवी कीदृशः शब्दः? दीर्घ दैवी इकारांत दीर्घ दीर्घ इकारान्त इकारांत शब्दः ईकारान्त स्त्रीलिंगः दैवी शब्दः। सुंदर। संस्कृतं संस्कृतं कीदृशः शब्दः स्मरन्ति वा? हलन्त नपुंसकलिङ्गं नपुंसकलिङ्गं हलन्त द्वितीय संस्कृतं हलन्त शब्दः। अन्ते म हलन्त अस्ति न महोदय? अरे म अस्ति, मूल शब्दः कः? संस्कृत त संस्कृत। तर्हि अत्र अन्तिमाक्षरं किम् अस्ति? अजन्त संस्कृतम अजन्त। अकारान्त। सर हम लोग जब प्रथमा विभक्ति प्रथमा दीक्षा पढ़ते थे तब संस्कृत शब्द अकारांत नपुंसकलिंग था। अभी हम दक्षता में आए हैं, हलंत शब्द भी पढ़ते, इसलिए ऐसा करना है। एवं अस्ति वा? एकवारं परिचयः अभवत् अकारान्त नपुंसकलिङ्ग। अत्र हलन्त शब्दः अन्ये शब्दाः सन्ति, तान् वयम् अग्रे पठिष्यामः। संस्कृत शब्दः अकारान्त नपुंसकलिङ्ग। पुष्पम पुष्पम इति मकारान्तः नास्ति। पुष्प शब्दः अकारान्त नपुंसकलिङ्ग। पुस्तकम मूल शब्दः पुस्तक। मूल शब्दं वयं पश्यामः। मूल शब्दे यः अन्तिमः वर्णः यत् अन्तिमम् अक्षरं तस्य आधारेण निश्चय। पुस्तकं पुष्पं फलम् अन्तिम अक्षरं म नास्ति। मूल शब्दे अन्तिम अक्षर एव अन्तिमः। पुस्तक पुष्प समीचीनं। सुभाषित संस्कृत। तर्हि संस्कृतम् अकारान्त नपुंसकलिङ्गः प्रथमा विभक्तिः। एवं सुभाषितं वयं पठामः तदापि किञ्चित् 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 मनसि एतत् चिन्तनं चलतु। पाठं स्वीकृत्य प्रश्नाः सन्ति। द्वे स्मृति प्रसिद्धे स्तः। के द्वे स्मृति प्रसिद्धे स्तः? अहं वदामि। हाँ, रेखा महोदय स्वागतम्। मनुस्मृति याज्ञवल्क्यस्मृति प्रसिद्धे स्तः। पुनः एकवारम् उत्तरं स्पष्टं। मनुस्मृतिः याज्ञवल्क्यस्मृतिः प्रसिद्धे स्तः। मनुस्मृतिः याज्ञवल्क्यस्मृतिः च इति द्वे स्मृति प्रसिद्धे स्तः। अथवा मनुस्मृति याज्ञवल्क्यस्मृति शब्दद्वयं मेलयित्वा वयं वदामः श्रुति स्मृति। मनुस्मृति याज्ञवल्क्यस्मृति। मनुस्मृतिः एकस्य एकवचनम् आगतं तर्हि द्वितीयस्य कृते द्विवचनं न भवति। मनुस्मृतिः याज्ञवल्क्यस्मृति न। मनुस्मृतिः याज्ञवल्क्यस्मृतिः च अथ मनुस्मृति याज्ञवल्क्यस्मृति द्वे स्मृति प्रसिद्धे स्तः। उत्तमम्। द्वितीयः प्रश्नः अस्ति चतुर्दशसु भुवनेषु के द्वे भुवौ प्रसिद्धे स्तः। चतुर्दश भुवनानि सन्ति, अत्र द्वे भुवौ प्रसिद्धौ स्तः। के द्वे भुवौ प्रसिद्धौ स्तः? भूः भुवः च चतुर्दशसु भुवनेषु प्रसिद्धे स्तः। सुन्दर। भूलोकः इत्युक्ते किम्? पृथ्वी। पृथ्वी पृथ्वीलोकः। भुवः लोकः तस्य द्वितीयं नाम अस्ति वा? स्वर्गलोकः। भुवनेषु अत्र जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। स्वर्ग शब्दः आगतः खलु। स्वर्गलोकः पृथ्वीलोकः। चतुर्दशसु भुवनेषु पृथ्वीलोकः प्रसिद्धः अस्ति तथा स्वर्गलोकः। यदापि वार्ता भवति तर्हि वयं स्वर्ग इति शब्दम् अवगच्छामः तर्हि एकस्य लोकस्य कल्पना एकस्य लोकस्य चिन्तनं मनसि आगच्छति। इतः अतिरिक्तम् अन्यानि अपि भुवनानि सन्ति, तावन्ति अस्माकं व्यवहारे प्रसिद्धानि न सन्ति। यावन्ति प्रसिद्धानि एतानि सन्ति अथवा एते द्वे भुवौ एतौ द्वौ लोकौ स्तः।
सम्यक्। अग्रिमः प्रश्नः कः अस्ति? कः पठति प्रश्नम्? अहं वदामि। वदतु गीता महोदय, प्रश्नमपि वदतु, उत्तरमपि वदतु। काः संसारस्य रज्जवः भवन्ति? प्रीतिः, स्नेहः, आशाः, तृष्णा, आसक्तिः इत्येताः संसारस्य रज्जवः भवन्ति। सुन्दरम्। रज्जवः इत्युक्ते किम्? रज्जु रज्जु इत्युक्ते किम्? बन्धनं। बन्धनस्य साधनं। सम्यक् अस्ति। रज्जवः। सुन्दरम्। रज्जु शब्दं स्वीकृत्य एकं वाक्यं वदति वा? एकवचने, द्विवचने, बहुवचने? अत्र तु प्रश्ने भिन्नं वाक्यमस्ति, किन्तु व्यवहारिकं किमपि वाक्यम्, अन्यत् वाक्यं वदति वा कोऽपि? अहं वदामि महोदय। आम्, स्वागतम्। मम समीपे एकः रज्जुः अस्ति। सुन्दरम्। मम समीपे द्वौ रज्जू स्तः। सुन्दरं, बहु उत्तमम्। मम समीपे बहूनि रज्जवः सन्ति। सुन्दरम्, उत्तमः प्रयत्नः, बहु सुन्दरं। बहवः भवन्ति। अत्र किञ्चित् सुधारः त्रिषु अपि वाक्येषु किञ्चित् सुधारः आवश्यकः, परिष्कारः आवश्यकः। भवती प्रयत्नं करोति वा पुनः परिष्कारं कर्तुम्, अथवा अन्यः कोऽपि करोति? अहं करोमि। वदतु। मम समीपे एकः रज्जुः एका रज्जुः अस्ति। मम समीपे द्वे रज्जू स्तः। मम समीपे बह्व्यः रज्जवः सन्ति। बह्व्यौ, बह्व्यः अथवा बहुः, बहु, बहवः उभयमपि सम्यक् अस्ति, स्त्रीलिङ्गे भवति। अथवा अनेकाः रज्जवः सन्ति। सुन्दरम्, उत्तमः प्रयत्नः। प्रथमं वाक्यं भवती एव उक्तवती आसीत् वा प्रथमवारम्? आं महोदय। द्वितीयवारमपि भवती एव उक्तवती? आमां विस्मृतवती। अस्तु, तर्हि एतत् कथम् अभवत्? अभ्यासेन। अहं सङ्केतं परिष्कारः आवश्यकः। पश्यतु, मस्तिष्कम् अस्माकं कार्यं करोति, केवलं तत्रात्मकम् अवधानम् आवश्यकं। वयं दोषान् कुर्मः, कदा कदा कुर्मः? रज्जुः स्त्रीलिङ्गशब्दः अस्ति इति अहं विस्मृतवती। समीचीनं, सम्यक्। दोषः कदा भवति? अत्र दोषस्य संभावना कदा भवति? वयं कदा कदा दोषं कुर्मः? त्रीणि कारणानि भवन्ति दोषस्य। कति कारणानि? त्रीणि। लिखन्तु, आवश्यकं तर्हि लिखित्वा स्थापयन्तु। दोषस्य त्रीणि कारणानि सन्ति। एकम् अज्ञानम्, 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 अज्ञानं, भिन्न भिन्न प्रदेशेषु उच्चारणं भिन्नमस्ति, किन्तु अज्ञानम्, अहं यद् वदामि भवन्तः अवगन्तुम् अर्हन्ति। अज्ञानं, ज्ञानस्य अभावः, अज्ञानं। यदि ज्ञानं नास्ति तर्हि दोषः भवति न वा? आम्, तर्हि एकं कारणमस्ति अज्ञानम्। एकमेव कारणं पर्याप्तं नास्ति, द्वितीयमपि कारणं सम्भवति दोषस्य। किं भवति? ज्ञानं तु अस्ति, पुनरपि दोषः भवति न वा? विस्मृति। स्मरणम्। अनवधानं। किम्? अवधानम् इत्युक्ते ध्यानम्। अधुना भवती जानाति, ज्ञानं तु अस्ति यत् एषः रज्जु अथवा एषा रज्जु, पुल्लिङ्ग स्त्रीलिङ्गं जानाति खलु? एषा रज्जु। किन्तु पुनरपि एषः रज्जु इति उक्तवती। अत्र किं कारणम्? अनवधानं, ध्यानं नास्ति।
वदामि प्रयत्नं करोमि किन्तु पूर्णं ध्यानं तत्र नास्ति अनवधानम् एकं कारणम् अज्ञानं द्वितीयम् अनवधानम् ज्ञानमपि अस्ति ध्यानमपि अस्ति पुनरपि कदाचित् दोषः भवति कथं भवति अभ्यासम् हाँ अनभ्यासः अभ्यासस्य अभावः कुत्रचित् ज्ञानस्य अभावः कुत्रचित् ध्यानस्य अभावः और कुत्रचित् अभ्यासस्य अभावः एतानि त्रीणि कारणानि भवन्ति यदा वयं भाषा विषये दोषं कुर्मः तदा मुख्यरूपेण एतानि कारणानि अज्ञानम् अनवधानम् अनभ्यासः वदन्ति वा एकवारं कानि कारणानि अज्ञानम् अनवधानम् अनभ्यासः तर्हि वयं किं कुर्मः अत्रैव ध्यानं स्थापयामः यत् ज्ञानम् अस्ति अथवा न ज्ञानम् अस्ति अत्र एतत् वाक्यम् उक्तवती अत्र यदि ध्यानमपि अस्ति तदापि अनभ्यासः अपि कारणं सम्भवति अस्तु उत्तमः प्रयत्नः अग्रे इतोपि वाक्यं वक्तुं वयं प्रयत्नं कर्तुं शक्नुमः रज्जुः एषा रज्जुः अस्ति एषा श्वेतरज्जुः अस्ति एषा दीर्घा रज्जुः अस्ति मम गृहे उत्तमा रज्जुः अस्ति मम गृहे प्लास्टिक रज्जुः अस्ति मम गृहे कार्पास रज्जुः कॉटन कार्पास रज्जुः अस्ति महोदय अहं विस्मृतवती इति कारणेन कि मराठी भाषायां तथा च कोंकणी भाषायां राजु इति वदति तत् पुल्लिङ्गे अस्ति आमां चिन्ता मास्तु अहं केवलं बोधयामि भवत्याः दोषमिति न वदामि किन्तु भवत्याः माध्यमेन सर्वेषां कृते अहं बिन्दून् वदामि अत्र वयं ध्यानं कुर्मः जानामि महोदय अहम् एवमेव उक्तवती अतः एतत् केवलं भवतां ध्यानं भवतु अग्रे अपि वयम् एतस्य अभ्यासं कुर्मः इदं अधुना प्रारम्भः अस्ति अग्रे अपि वयम् इतोपि उत्तमं पठितुं प्रयत्नं कुर्मः चतुर्थः प्रश्नः चतुर्थं प्रश्नं कः पठति अहं वदामि पार्वती महोदय अस्माकं संस्कृतेः बीजं किम् अस्ति वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति सुन्दरं वसुधैव कुटुम्बकम् अस्माकं संस्कृतेः बीजम् अस्ति वसुधैव अत्र शब्दद्वयम् अस्ति जानाति वा कः कः सः शब्दः वसुधा एव वसुधा एव वसुधा एव वसुधा एव वसुधा प्लस एव महा महा प्लस औषधि महौषधि एवमेव वसुधा प्लस एव वसुधैव सदा सदा अधिकम् एव किं भवति सदैव सर्वथा सर्वदा एव सदैव सर्वदा सर्वदैव सर्वदैव तथा अधिकम् एव तथैव एवमेव अत्रापि अस्ति वसुधा अधिकम् एव वसुधैव वसुधा एतस्य पर्यायवाची शब्दः कः पृथ्वी वसुन्धरा धरती वसुन्धरा वसुधा पृथ्वी सुन्दरी इतोपि ह्रस्व इकारान्त स्त्रीलिङ्ग शब्दः अस्ति वा तस्य पर्यायवाची वसुधा अवनी महोदय ह्रस्व इकारान्त भूमिः ह्रस्व इकारान्त अस्ति दीर्घ ऊकारान्त पर्यायवाची शब्दः अस्ति वा ऊर्मि दीर्घ ऊकारान्त दीर्घ उकार आदि न वदामि अंत भूः ऊर्मि शब्द किरणम उर्वी होगा ना सर उर्वी दीर्घ उकार आदि शब्द उर्वी अस्तु सम्यक् अस्ति एवं प्रकारेण वयं शब्दानां ज्ञानं कर्तुं शक्नुमः पञ्चमः प्रश्नः अस्ति वाल्मीकिः रामोक्तिमाध्यमेन रामायणे किं वदति जननी जन्मभूमिश्च जननी जन्मभूमिश्च
स्वर्गादपि गरीयसी रामोक्तिमाध्यमेन रामायणे वदति। वाल्मीकिः रामायणे रामोक्ति माध्यमेन एतत् वदति। जननी जन्मभूमिश्च स्वर्गात् अपि श्रेष्ठा अस्ति, गरीयसी अस्ति। सम्यक्। अग्रे चलामः। अभ्यासं पूर्णं कृतवन्तः सर्वे? भाषा वचनं किमस्ति? भाषाः किं वचनं? बहुवचनम्। अन्त्यनिर्देशः किमन्तः शब्दः? आकारान्त स्त्रीलिंग। आकारान्त स्त्रीलिंग। सुंदर। श्रुतिः किमन्तः शब्दः? रसैकारान्त शब्दः। किमन्तः? स्त्रीलिंग शब्दः। वचनं किम्? एकवचनं। स्मृति कीदृशः शब्दः? किमन्तः शब्दः? किं वचनं? द्विवचन। स्त्रीलिंग शब्दः स्त्रीलिंग शब्दः। गरीयसी कीदृशः शब्दः? स्त्रीलिंग शब्दः। दीर्घ ईकारांत शब्द अस्ति। जन्मभूमिः गरीयसी, जननी गरीयसी, जननी जन्मभूमिः च गरीयसी अस्ति। एवं एकवचने गरीयस्यौ स्तः। समीचीनम्। जन्मभूमिः स्वर्गात् गरीयसी अस्ति, जननी स्वर्गात् गरीयसी अस्ति। अग्रे तृतीयः पाठः अस्ति। प्रथमः सबकः तृतीयः पाठः अजन्त नपुंसकलिंग शब्दानां पाठः अस्ति। किञ्चित् वयं नपुंसकलिंग शब्दानाम् अभ्यासं कुर्मः। अजन्त इत्युक्ते स्वरान्त पुल्लिंग शब्दाः तु सन्ति एव, स्वर अन्ते अस्ति तादृशाः नपुंसकलिंग शब्दाः अपि सन्ति। केवलं तेषां किञ्चित् प्रारम्भिकं परिचयं कृत्वा एतं वर्गं वयं सम्पन्नं कुर्मः। तर्हि अत्र वाक्यानि सन्ति। कः पठति एतानि वाक्यानि? शुचि भवती शुचिः पठति वा? एतानि वाक्यानि दृष्ट्वा पठितुं शक्नोति खलु? पठतु। पृष्ठसङ्ख्यां वदतु। प्रथमं पृष्ठसङ्ख्या का अस्ति? पश्यतु अत्र। पृष्ठसङ्ख्या 39। 39। प्रथमस्तबक तृतीय पाठ अजन्त नपुंसकलिङ्गाः शब्दाः। सूचना सावधानं पठत। ध्यान से पढ़े। आकाशात् वारी पतति। पाठ्यबिन्दुः अपि वदतु। पाठ्यबिन्दुः इकारान्त नपुंसकलिङ्ग। इकारान्तः नपुंसकलिङ्गः। इकारान्तः नपुंसकलिङ्गः। आकाशात् वारी पतति। सुन्दर। हरिणस्य पक्षी रमणीयम्। सुन्दर। चतुर्थं वाक्यं पठ। माता दधी मथनाति। एतस्य अस्ति भग्नम्। सुंदर। माता दधी मथनाति, इस वाक्य को आप करेक्ट कर दीजिए। थोड़ा सा मुद्रण दोष है अथवा अनवधान का दोष है। यहाँ पर घटे दधी अस्ति, दधी मथनाति। मथनाति मतलब मथता है, विलोना करना। दधी मथनाति। अत्र दधी द्वितीया विभक्ति अस्ति, मथनाति इति अर्थ जानन्ति खलु? वाक्यं प्रथमा विभक्त्याः आवश्यकमस्ति। अतः दधी मथनाति। तस्य स्थाने घटे दधी अस्ति कर्तुं शक्नुमः खलु?
घटे दधि अस्ति। एतत् वाक्यं द्वितीया विभक्त्यां चलति। घटे दधि अस्ति। द्वितीय विभक्ति में बनाना है? नहीं, बनाना नहीं है, अभी हमने द्वितीया सीखी नहीं है ना, अधुना प्रथमा विभक्तिं पठामः। आम् आम्। अतः अत्र एतत् वाक्यम् अनुचितं। द्वितीया विभक्तिं यदा पठामः तदा आवश्यकम्। तर्हि अधुना प्रथमा विभक्त्याः प्रयोगं कुर्मः। घटे दधि अस्ति। शब्दः परिवर्तितः न भवति, शब्दः दधि इति दधि एव भवति, किन्तु अहं जलं पिबामि का विभक्तिः? द्वितीय। हाँ, घटे जलम् अस्ति का विभक्तिः? द्वितीय। घटे जलम् अस्ति न अस्ति है ना, तो प्रथमा विभक्ति है। हाँ, तर्हि जलम् इति समानमस्ति, किन्तु घटे जलम् अस्ति द्वितीया अथवा प्रथमा? प्रथमा। प्रथमा। अहं जलं पिबामि, अत्र प्रथमा अथवा द्वितीया? द्वितीया। द्वितीया। एवमेव अत्र नपुंसकलिङ्गे प्रथमा द्वितीया रूपसमानता भवति, किन्तु अर्थभेदः भवति। शुचि, अत्र इकारान्त नपुंसकलिङ्ग शब्दाः सन्ति वा वाक्ये? भवती वाक्यानि उक्तवती, 4 वाक्यानि। किं कः शब्दः अस्ति नपुंसकलिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग इकारान्त? वारी। आकाशात् वारी पतति, कः शब्दः? वारी। सुन्दरं, वारी नपुंसकलिङ्ग शब्दः इकारान्त। अग्रे द्वितीय वाक्ये दधि। दधि, दधि शब्दः इकारान्त नपुंसकलिङ्ग। तृतीयः शब्दः अक्षि। हाँ, अक्षि शब्दः इकारान्त नपुंसकलिङ्ग शब्दः। अग्रे अस्ति। अस्ति, अस्ति शब्दः इकारान्त नपुंसकलिङ्ग। यदा वयं सञ्चिका निर्माणं कुर्मः, टिप्पणी पुस्तिका निर्माणं कुर्मः, तत्र इकारान्त नपुंसकलिङ्ग शब्दानाम् एका सूची भवति, तत्र एतान् शब्दान् लिखामः। वारी इत्युक्ते किम्? वारी जलं। हाँ, आकाशात् जलं पतति, आकाशात् वारी पतति। सुन्दरम्। हरिणस्य अक्षि, अक्षि इत्युक्ते किम्? नेत्रं। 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 दधि इत्युक्ते किम्? दही। दही। कर्ड, दही। सम्यक्। अस्थि, अस्थि इत्युक्ते किम्? अस्थि इत्युक्ते किम्? पार्वती महोदय। अस्ति दधि है न? अस्ति नहीं, अस्थि। चतुर्थं वाक्यं पश्यतु। हड्डी। एतस्य हाथ। हड्डी। हड्डी। बोन। बोन। अस्थि इत्युक्ते हड्डी। एते 4 शब्दाः इकारान्त नपुंसकलिङ्ग शब्दाः। सुन्दरम्। अग्रिमवाक्यानि कः पठति? समीक्षा महोदय, भवती पठति वा? आं महोदय। कृपया पठतु। कूप्यां मधु अस्ति। यही है सर। आमाम्। अग्रे बालकस्य नेत्राभ्याम् एकैकम् अश्रु पतति। एकैकम् अश्रु पतति, एकवचनम्। एकम् अश्रु, द्वे अधिकं भवति, द्विवचनम्, अतः एकैकम् अश्रु पतति। अग्रे कृषकस्य श्मश्रु कृष्णम्। अग्रे वीरस्य जानु दृढम्। सुन्दरं, बहु उत्तमं। 4 वाक्यानि सन्ति। अत्र उकारान्त नपुंसकलिङ्ग शब्दाः एतेषु वाक्येषु सन्ति। कः शब्दः अस्ति? प्रथमवाक्ये कः शब्दः? कः शब्दः? मधु।
मधु सुंदर। द्वितीय वाक्ये कः शब्दः उकारांत नपुंसकलिंग शब्दः अश्रु अश्रु सुंदर। तृतीय वाक्ये कः शब्दः श्मश्रु श्मश्रु। मधु इति अर्थं भवन्तः जानन्ति वा? मधु इत्युक्ते हनी हनी शहद। हाँ, अश्रु अपि जानन्ति वा? हाँ हाँ सर अस्ति वा सर्वेषां समीपे? हाँ सर अन्तः अस्ति अथवा बहिः अस्ति? अन्तः अस्तु अस्तु, बहिर्न आगतं, सम्यक् अस्ति। प्रसन्नतायाः अस्ति अथवा दुःखस्य? समीचीनं। हर्षस्य समीचीनं। कृषकस्य श्मश्रुः श्मश्रु कृषकस्य श्मश्रु। श्मश्रु इत्युक्ते किम्? दाढीमुच् दाढ़ी दाढीमुच् दाढीमुच् अस्ति, कृष्णमेव अस्ति खलु? एषः कृषकः अस्ति, कृषकस्य श्मश्रु कृष्णम् अस्ति। सुन्दरम्। चतुर्थ वाक्यमस्ति, अत्र उकारान्त नपुंसकलिङ्ग शब्दः अस्ति वा? जानु जानु। जानु इत्युक्ते किम्? घुटना घुटना। जानु इत्युक्ते घुटना। वीरस्य जानु दृढम्। अत्र कृष्णम् इति किमर्थं लिखितमस्ति? कृष्णः न लिखितं, कृष्णा न लिखितं, कृष्णं किमर्थं लिखितं? नपुंसकलिंग शब्दस्य नपुंसकलिंग काली। श्मश्रु कृष्णं। दृढम् इति किमर्थं लिखितं? दृढः न लिखितं, दृढा न लिखितं। जानु शब्द नपुंसकलिंग नपुंसकलिंग हाँ, एतत् मनसि आवश्यकम्। एकैकम् एकैकं किमर्थं लिखितम्? एकः एकः न लिखितम्, एका अश्रु न लिखितम्, एकम् अश्रु किमर्थं लिखितम्? अश्रु शब्द नपुंसकलिंग हाँ, तर्हि एकैकं शब्द अत्र नपुंसकलिङ्ग अस्ति, अतः लिखितं। स्पष्टम्? एतेषाम् अर्थमपि अवगतवन्तः? एतानि वाक्यानि पठत। आकृतिः भवती पठति वा एतानि वाक्यानि? हाँ, सूचिः लिखति नी घुटना जानु इत्युक्ते। आकृतिः अस्ति वा? अस्तु। अन्य कः पठति? वैशाली महोदय। सीमा महोदय। हाँ सर। भवती पठतु। एतानि वाक्यानि पठत्। वारी वहति। दधि मधुरम् अस्ति। हाँ, एतत् वाक्यम् एकवचने प्रथमा विभक्ति। दधि मधुरम् अस्ति, सम्यक्। अक्षि सुन्दरम् अस्ति। मधु स्रवति। वस्तु अस्ति। अम्बु पतति। वारी वारी शब्दः कीदृशः? इकारान्तः नपुंसकलिङ्ग शब्दः। दधि शब्दः कीदृशः? दधि नपुंसकलिंग। हाँ, वारी शब्दः इकारान्त नपुंसकलिङ्ग शब्दः। हरि हरि शब्दः कीदृशः? हरि शब्द हरि हरि पुल्लिंग शब्द हरि शब्दः इकारान्त पुल्लिङ्गः। तर्हि शब्दं दृष्ट्वा एव तस्य अभ्यासं कुर्मः, तर्हि शब्दः पुल्लिङ्गे अथवा नपुंसकलिङ्गे इति ज्ञानं सम्यक् भवति। हरि इकारान्त पुल्लिङ्गः, मूर्ति इकारान्त स्त्रीलिङ्गः, वारी इकारान्त नपुंसकलिङ्गः। कथं ज्ञानं भवति? अभ्यासेन। दधि अक्षि इकारान्त नपुंसकलिङ्ग। अतः एतेषां शब्दानाम् एवमेव अन्तिम अक्षर अनुसारं सूची निर्माणम् आवश्यकं। मधु स्रवति स्रवति, अतः स्त्रवति नास्ति, त्र स्त्री स्त्र नास्ति, स अधः र स्रवति। स्रवति इत्युक्ते किम्? श्रवति स्रवति इत्युक्ते किम्? बहता है। बहना
बहना। हाँ, बहता है, बहता है, लीक होता है। वस्तु अस्ति, वस्तु शब्दः कीदृशः? वस्तु शब्द नपुंसकलिंग शब्दः। उकारान्त नपुंसकलिङ्ग शब्दः। उकारान्त नपुंसकलिङ्ग। अम्बु, अम्बु इत्युक्ते किम्? पानी जलम। पश्यतु, वारी, अम्बु, जलम पर्यायवाची शब्दाः। वारी शब्दः इकारान्त नपुंसकलिङ्ग, अम्बु शब्दः उकारान्त नपुंसकलिङ्ग, जल शब्दः अकारान्त नपुंसकलिङ्ग, एवं भिन्न भिन्न लिंगानि सन्ति। अहम अम्बु पिबामि, अहम वारी पिबामि, अहम जलम पिबामि। घटे जलम अस्ति, घटे वारी अस्ति, घटे अम्बु अस्ति, किमपि वक्तुं शक्नुवन्ति। अधुना यदा वयं नपुंसकलिङ्ग शब्दान् पठामः दक्षता पाठ्यक्रमे स्मः, तर्हि एतेषां शब्दानां वयं वाक्ये व्यवहारं कुर्मः। अहं जलं पिबामि, न, जलं कदा पीतवन्तः? प्रमाणपत्रवर्गे। अधुना किं पिबामः? अहम वारी अहं वारी पिबामि, अहं अम्बु पिबामि। हाँ, यथा यथा अस्माकं धनम् अधिकं भवति, आर्थिक स्थितिः सुदृढ़ा भवति, तर्हि अस्माकं जीवनस्य अस्माकं शैली अपि परिवर्तिता भवति खलु। प्रथमं सामान्य अस्ति दूरवाणी, अनन्तरं स्मार्ट्फोन् आगच्छति, अनन्तरम् ऐफोन्। एवमेव शब्दानामपि समृद्धिः आगच्छति, तदा तेषां शब्दानां प्रयोगमपि परिवर्तयामः, शब्दानां प्रयोगशैलीमपि वयं वर्धयामः। अहं जलं पिबामि, न, प्रथमवर्षे जलं पीतवन्तः, अधुना अहं वारी पिबामि, अहं वारी पिबामि। कूप्यां वारी अस्ति, कूप्याम् अम्बु अस्ति, अहम अम्बु पिबामि। वारी अम्बु। एवमेव अन्येषां शब्दानामपि वयं मम एकम् अक्षि अस्ति, मम द्वितीयम् अक्षि अस्ति, अक्षिद्वयम्, अक्षि शब्दस्य द्विवचनमपि वयम् अग्रे पठामः। तर्हि एतेषां शब्दानामेव वयं वाक्ये प्रयोगं कुर्मः। अत्र स्थूलाक्षरैः लिखितानि पदानि अजन्त नपुंसकलिङ्ग शब्दानां कस्याः विभक्त्याः एकवचनरूपाणि सन्ति? मायाः एकवचनरूपाणि सन्ति। सुन्दरम्। अत्र केवलं किञ्चित् दृष्ट्वा गच्छामः, अहमेव एतानि वाक्यानि वदामि, आगामी वर्गे वयं पठामः। प्रथमा विभक्तिः त्रिषु वचनेषु, पृष्ठ संख्या 140। अक्षि सुंदरम अस्ति, अक्षि, अक्षि सुंदरम अस्ति, अक्षि, अक्षि, अक्षि सुंदरम अस्ति, अक्षि सुंदरम अस्ति। अक्षिणी, अक्षि शब्द और पीछे क्या लगा दिया? णी, दीर्घ ई। अक्षि मध्ये परिवर्तनं नास्ति, अक्षि णी सुंदरे स्तः। अक्षि, क्ष मूर्धन्य श आगच्छति, क्ष में मूर्धन्य श होता है क्या? अस्ति वा? हाँ महोदय। क तथा मूर्धन्य श मिलित्वा क्ष इति भवति खलु। अतः न स्थाने न अस्ति, अक्षिणी, अक्षिणी सुंदरे स्तः। अक्षि सुंदरम अस्ति, अक्षिणी सुंदरे स्तः, अक्षिणी। अब यहां पर क्या कर दिया? जलम, जले, जलानि, अ को आ करते थे, जल, जलानि। अक्षि, अक्षिणी। द्विवचने तथा बहुवचने एषः एव भेदः। द्विवचने मूल शब्द अस्ति, तस्य पृष्ठतः दीर्घ नि स्थापयामः अथवा दीर्घ अणि स्थापयामः। बहुवचने अणि अस्ति, ह्रस्वः भवति, तस्मात् पूर्ववर्णः ई अस्ति, सः दीर्घः। अक्षि, अक्षिणी न, अक्षि,
अक्षि अक्षिणी अक्षिणी द्विवचनमस्ति अक्षिणी और बहुवचने अक्षिणी वदन्ति एकवारम् अक्षि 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 अक्षिणी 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 वारी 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 वारिणी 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 दधि दधी दधिनी दधिनी दधीनि दधीनि स्पष्टम् एतत् ऊकारान् स्त्रीलिङ्ग शब्दः अस्ति श्मश्रु श्मश्रु कृष्णं कृष्णम् अस्ति हाँ श्मश्रु शब्दः अस्ति तस्य पृष्ठतः अपि णि श्मश्रूणि न श्मश्रूणि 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 कृष्णे स्तः बहुवचने श्मश्रु उ अस्ति ऊपर ई था ई को दीर्घ किया था यहाँ उ है तो उ को दीर्घ करना श्मश्रूणि वस्तु वस्तु वदन्तु वस्तु द्विवचनं वस्तूनि वस्तूनि बहुवचनं वस्तूनि वस्तु वस्तूनि वस्तूनि अम्बु अम्बुनि अम्बूनि मधु एकवचनम् किं भवति मधु अम्बु अरे मधु हाँ मधु एकवचनं मधु द्विवचनं मधुनी मधुनी बहुवचनं मधुनी वारी एकवचनं वारी द्विवचनं बहुवचनं क्या बात है सर्वं जानन्ति वारीणि वारीणि समीचीनं बहु उत्तमं सर्वं जानन्ति पंडिताः सर्वे जानु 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 जानुनी सुन्दरम् एवमेव अग्रे अपि वयम् अन्यान् नपुंसकलिङ्ग शब्दान् पठामः भवन्तः स्वेच्छया एतानि वाक्यानि पठन्तु पठित्वा आगच्छन्तु आगामी वर्गे वयम् एतस्य विषये पठामः अग्रे उकारान्त अजन्त नपुंसकलिङ्ग शब्दानां पाठः अस्ति पुष्पं पुष्पं विचिन्वित एतं पाठं वयं पठिष्यामः तस्मात् पूर्वम् एतान् अभ्यासान् अपि वयं पश्यामः यदि कष्टमस्ति तर्हि वर्गे अपि वयम् एतस्य समाधानं कुर्मः यथा पुल्लिङ्ग शब्दान् वयं पठितवन्तः तथैव अत्र नपुंसकलिङ्ग शब्दाः सन्ति समानरूपेण किन्तु पुनरपि आवश्यकं तर्हि वर्गे एतस्य विषये वयं चर्चां कुर्मः अत्र अधुना वर्गम् अत्रैव स्थगयामः अन्यः कोऽपि प्रश्नः अस्ति तर्हि वयं तस्य विषये चर्चां कुर्मः दक्षता अध्ययने कुत्रापि क्लेशः अस्ति कष्टम् अस्ति कष्टं तु नास्ति अभ्यासे नास्ति सम्यक् अस्ति नमो नमः शुभ संध्या अक्षय महोदय स्वागतम्
अद्य वयम् अजन्त स्त्रीलिंग शब्दानां पाठः अस्ति, तस्य किञ्चित् अभ्यासं कृतवन्तः। अन्यच्च अजन्त नपुंसकलिंग शब्दानाम् अभ्यासस्य पूर्व अभ्यासं दृष्टवन्तः। पाठं पूर्व। आगामी वर्गे अजन्त नपुंसकलिंग शब्दानां पाठः पुष्पं पुष्पं विचिन्वितः विचिन्वित एषः पाठः अस्ति। एतं पाठं वयं पठिष्यामः। एकवारं शान्तिमन्त्रेण वयं वर्गं सम्पन्नं कुर्मः। प्रथमां पङ्क्तिम् अहं वदामि, अन्ये सर्वे मा वदन्तु। अनन्तरं मम प्रथमा पङ्क्तिः सम्पन्ना भवति, वयं सर्वे अपि मिलित्वा पूर्णं मन्त्रं वदामः। माइक सर्वे अपि म्यूट स्थापयामः। हाँ, शनैः शनैः वयं रेकॉर्डिंग यूट्यूब उपरि स्थापयामः। अधुना प्रथमदीक्षायाः प्रारम्भं कृतवन्तः स्मः, अग्रे द्वितीयदीक्षायाः अपि कुर्मः। यदि चैनल सब्सक्राइब न कृतवन्तः तर्हि कुर्वन्तु, यदा अहं स्थापयामि सूचना आगच्छति। सब्सक्राइब कृत्वा तत्र बेल आइकन अस्ति, बेल आइकन प्रेष नोदयन्तु, नोदनं कुर्वन्तु, नोदन्तु। सम्यक् उपविशामः। शान्तिमन्त्रः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। पूर्णः मन्त्रः अस्ति। अत्र प्रथमां पङ्क्तिम् अहं वदामि एकवारं, भवन्तः शृण्वन्तु। अनन्तरम् एतं पूर्णमपि मन्त्रं मया सह मिलित्वा वदन्तु। माइक आपको म्यूट ही रखना है, केवल बोलना है। ओम सर्वे भवन्तु सुखिनः, ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। नमो